अदृष्ट्या जानकीं सीताम् अब्रवीत्वचनं कपिः भूयस्थं लोलिता लङ्का रामस्य चरता प्रियम् नहि पश्यामि वैदेही सीतां सर्वां दशोभनां पल्वलानि सकाकानि सरांसि चरितप्रदा नद्यो नूपमनां ताश्च दुर्गाश्च धरणी धरा लोलिता वसुधा कर्ता नहि पश्यामि जानकी इह सम्पातिनां सीता रावणस्य निवेशने आख्याता पुत्रधारेण न च पश्यामि तामहम् किं नु सीता तवैदेहि मैथिली जनकात्मजा रावणं दुष्टचारिणम् शीघ्रमुत्पतो अन्ये सीतामागाय रक्षसः विद्यतो रामबाणानाम् अन्तरा पतिता भवेत् अथवाह्रियमाणाय परिसिद्धनिषेविते मन्ये पतितमार्याय हृदयम् प्रेक्षसागरम् रावणस्योर्वेर्येण भुजाभ्याम् पीडितेन च तया मन्ये विशालाक्ष्या त्यक्तम् जीवितमार्यया